व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागतीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अन्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य तत्रापि अत एकहलमध्यानादेशादेर्लिटि इति सूत्रस्य विषये विचारः प्रचलति। पूर्वदिने अत एकहलमध्यानादेशादेर्लिटि इति सूत्रस्य विषये काशिका ग्रन्थे यादृशं प्रतिपादनं वर्तते तस्य विवेचनं जातमासीत्। अत एकहलमध्यानादेशादेर्लिटि इति सूत्रविषये तत्र शङ्काद्वयं तत्र जातम्। प्रथमा शङ्का एवम् आसीत्, यणोपदेशाः वर्तन्ते, ये च षोपदेशाः वर्तन्ते, तत्र धात्वादेशः सः इति सूत्रेण सकारादेशः भवति। यथा सः मर्षणे इति धातुः वर्तते, सेहे सेहाते सेहिरे सेहिरे इति रूपं तस्य भवति यत्त्वाभ्यासलोपे कृते सति। एवं णम धातुः वर्तते, ननाम नेमतुः नेमुः इति रूपं तस्य भवति यत्त्वाभ्यासलोपे कृते सति। एतेषु सूत्र तत्र धातुषु विषये एतस्य प्रवृत्तिर्कथं स्यात्, यतो हि अनादेशादेर्लिटि, अत्र अनादेशादेः इति तत्र उक्तं वर्तते, अत्र तु सादेशः वर्तते। अत्र तस्य विषये भाष्यकारेण तत्र विचारितवान् यत् अत्र तादृशः दोषः नास्ति। कारणं तत्र वर्तते यत् लिटा अत्र आदेशादिं विशेषयामः, अर्थात् लिटि परे यः आदेशः भवति तथा भूतः यः धातुः तत्र त्वाभ्यासलोपः न भवति। अत्र धात्वादेशः सः णोनः इति सूत्राभ्यां यत्र स्वस्वस्थले आदेशः विहितः तत्र तु लिटि परे नास्ति, अपि तु अनैतिकः सः षकारस्य स्थाने सकारादेशः, णकारस्य स्थाने नकारादेशः वर्तते इति कृत्वा तत्र दोषः नास्ति। एकः अपरोपि विचारः समागतः यत् एवं भवति, यत्र तत्र प्रकृतिजशानां प्रकृतिजशः, प्रकृतिचराणां प्रकृतिचरः इति अपि आदेशः भवति, यत्र न कश्चन आदेशः। यथा पच धातुः, अत्र पच धातोः यः पकारः वर्तते सः प्रकृतिचरः, प्रकृतिचर वर्तते, अतः प्रकृतिचरां प्रकृतिचरः इति कृत्वा अत्र पच इति पकारस्य स्थानेपि पो इति आदेशः जातः। तत्र पपाच पेचितुः पेचु इति न भवितुमर्हति। अयमपि विचारः तत्र सञ्जातः। तद्विषये अपि अत्र विचारः सञ्जातः। तत्र तस्मिन् विचारसमये तत्र भाष्यकारः अत्र कथयति यत् पूर्वं तु अयं विचारः समागतः, अत्र लिट् ग्रहणस्य तत् प्रयोजनं भिन्नं वर्तते, यत् पक्ता पक्तुम् इत्यत्र न स्यात्। यद्यपि एतस्य
शंका येयं शंका तत्र निराकृता यतो हि किंगित् इत्यपि वर्तते अत्र पक्ता पक्तुम् इत्यत्र त्रिच प्रत्ययः तुमुन् प्रत्ययः कित् नास्ति तर्हि तद्विषये भिन्नम् उदाहरणं दत्तमासीत् पक्वः पक्वान् इत्यत्र प्राप्नोति तत्रापि उक्तम् अभ्यास लोपसंनियोगेन एत्वम् उच्यते न च अत्र अभ्यास लोपं पश्यामः अतः अत्रापि न स्यात् तर्हि अन्यत् उदाहरणं पापच्चे इति दत्तम् तत्र भाष्यकारः कथयति अत्रापि न भवितुमर्हति यतो हि अत्र एत्वाभ्यास लोपोऽपि प्राप्नोति दीर्घः अपि प्राप्नोति दीर्घत्वम् अत्र बाधकं भविष्यति तदा उच्यते न प्राप्य अभ्यास विकारे एत्वम् आरभ्यते तद् यथा असौ अनभ्यास विकारान् बाधते एवं दीर्घत्वं भी बाधेत इति एतः शंका तत्र उत्थापिता तद्विषये भाष्यकारः कथयति भवतु नाम इत्थं भवितुमर्हति किन्तु अभ्यास विकारेष्वपि ज्येष्ठ मध्यम कनीयांसाः प्रकाराः भवन्ति इत्युक्तवान् भाष्यकारः अत्र प्रश्नः भवति ज्येष्ठ मध्यम कनीयांसाः प्रकाराः भवन्ति इत्यस्य किं तात्पर्यम् कस्य ज्येष्ठत्वं कस्य मध्यमत्वं कस्य कनीयांस्त्वम् इति विचारः प्रवर्तते तत्र कैयटः कथयति अत्र मध्यमापेक्षया उत्सर्गस्य प्रकर्ष सद्भावात् कनीयान् उत्सर्गः अल्पतरः भवति मध्यमा कः वर्तते मध्यमा यः कस्यचित् बाधकः भवति कस्यचित् बाध्यः भवति ज्येष्ठः कः ज्येष्ठः यः बाधकस्यापि बाधकः भवति एवं तात्पर्यं किं वर्तते यह मध्यमापेक्षा उत्सर्गस्य प्रकर्ष सद्भावात् कनीयान् उत्सर्गः यः वर्तते सः अल्पतरः भवति सः कनीयान् इत्यस्य मध्यमा यः कस्यचित् बाधकः भवति कस्यचित् बाध्यः भवति ज्येष्ठः यः बाधकस्य बाधकः भवति तात्पर्यं किम् आयातमत्र अत्र एवं वर्तते यथा अत्र यतो हि अभ्यास विकारेष्वपि ज्येष्ठ मध्यम कनीयांसः वर्तन्ते तत्र ह्रस्व हलादौ हलादिशेषौ उत्सर्गौ तत्र ह्रस्व हलादिशेषौ उत्सर्गौ अर्थात् कनीयान् रूपेण वर्तते तयोः दीर्घत्वम् अपवादः तत्र तस्य अवादः दीर्घत्वं भवति अतः दीर्घः मध्यमस्थानीयः तस्य बाधः एत्वं भवति तो एत्वम् अवाद प्रतिषेधात् दीर्घत्वं भविष्यति तो एवं अत्र दीर्घत्वम् अपवादः एत्वं च अतः एत्वाभ्यासलोक इति विषये तर्हि अत्र दीर्घत्वम् अत्र मध्यमस्थानीयः न भवति कथमिति यतो तस्यापि बाधकः अपवादः भवति तर्हि अत्र यद्यपि दीर्घत्वम् अबाधः कस्य भवति ह्रस्व हलादिशेषयोः उत्सर्गयोः बाधकः भवति दीर्घत्वम् अत्र एत्वं च अपवादः भवति तत्र अपवादः एत्वमपि वर्तते दीर्घत्वम् अपि वर्तते तेन अपवाद प्रतिषेधात् दीर्घत्वं भविष्यति पापच्यते इत्यत्र अर्थात् एत्वाभ्यास लोपस्य प्राप्तिः भवति दीर्घस्य प्राप्तिर्भवति अत्र एत्वम् अपवाद्य अपवादत्वात् प्रबाध्य दीर्घत्वं भविष्यति अनेन आयातं यत् एत्वं मध्यमस्थानीयः वर्तते दीर्घत्वं ज्येष्ठ स्थानीयं वर्तते तेन अत्र ह्रस्वहलादि शेषौ अत्र यत् सामान्य उत्सर्गो वर्तते तस्य तयोः अपवादः अत्र दीर्घत्वं भी वर्तते एत्वं भी वर्तते किन्तु अत्र पूर्वम् एत्वं प्राप्नोति तं प्रबाध्य अनन्तरम् अपवादस्य एत्वस्य प्रतिषेधकः भवति दीर्घः
एवं रूपेण अत्र प्रश्नः जायते। पापच्यते इत्यत्र अत्र ह्रस्वहलादिशेषयोः प्राप्तिर्भवति। तम प्रबाध्य अत्र यत्त्वं प्रवर्तते अबाधत्वात्। तत्र अबाधत्वात् प्रतिषिध्य अत्र प्रतिषेधयित्वा अत्र दीर्घत्वं भविष्यति इति भाष्यकारस्य कथनस्य आशयः। तो एवं रूपेण अत्र विचारः सञ्जातः पूर्वदिने। अत्र प्रश्नः भवति इह तर्हि बभणतुः बभणुः इत्याभ्यासादेशस्य असिद्धत्वात् एत्वं प्राप्नोति। बभणतुः बभाण बभणतुः बभणुः अत्र अभ्यासादेशस्य असिद्धत्वात् तत्र एत्वं प्राप्नोति। कथम असिद्धत्वं? पूर्वत्र सिद्धम् इति सूत्रेण। चकणतुः इत्यादौ एव तु प्रतिषेधः स्यात् इति तत्र उक्तं वर्तते। एतद् विषये भाष्यकारः कथयति फलिभजिग्रहणं तु ज्ञापकम् अभ्यासादेश सिद्धत्वस्य। अर्थात अत्र फलिभजिग्रहणं ज्ञापकम् अभ्यासादेश सिद्धत्वस्य। अर्थात एत्वाभ्यास विषये अत्र अभ्यासादेः असिद्धत्वं न भवति एत्व विषये। कथमिति? यतो हि तत्र एकं सूत्रं वर्तते एत्वाभ्यास विधायकम् अपरं। किंच तत् त्रिफलभजत्रपश्च। अत्र त्रिधातोः फलधातोः भजधातोः त्रपधातोः अत्रापि एत्वाभ्यासलोपः भवति। अत्र यथा भज धातुः वर्तते बभाज भेजतु भेजुः इति रूपं भवति। एवं फल धातु पफाल फेलतु फेलुः इति भवति। पश्यतु तावत्। अत्र एतस्य सूत्रस्य का आवश्यकता? यद्यपि त्रिधातोः त्रपधातोः विषये तथा नास्ति। तत्र ततार तेरतुः तेरु इति स्यात्, तत्रापि त्रेपुतुः त्रेपुः इति स्यात्, तत्र न दोषः। किन्तु फलधातोः भजधातोः अत्र तु अभ्यास विकारः भवति। पफाल इति भवति, बभाज इति भवति। तर्हि अत्रापि एत् विषये अत्र अभ्यासादिकार्यस्य असिद्धत्वात् स्वयमेव तत्र एत्वं स्यात्। किमर्थम्? अनेन सूत्रेण। अतः एतस्मिन् सूत्रे यत्र फलधातोः भजधातोः ग्रहणं कृतं वर्तते तेन ज्ञायते यत् एत्व विषये अत्र अभ्यासकार्यस्य अभ्यासादेशस्य असिद्धत्वं न भवति। एवं तत्र समाहितम्। यदा फलिभज्योर्ग्रहणं करोति तज्ज्ञाप्यति आचार्यः अभ्यासादेशः सिद्धः एत्वे इति। तत्र पुनः अपि अत्र विचारः प्रवर्तते। यद्येवं प्रथम तृतीयादीनाम् आदेशात् इत्वादेत्वाभावः। अर्थात प्रथम तृतीयादीनां तर्हि आदेशात्वात् एत्वं न प्राप्नोति। प्रथम तृतीयादीनां इत्यस्य किं तात्पर्यम्? प्रथम वर्णाः ये सन्ति ते सर्वेपि चर प्रत्याहारे आयान्ति। च ट त क प एते सर्वेपि चर प्रत्याहारे आयान्ति यथा पूर्वमस्माभिः उक्तम् आसीत्। एवं तृतीय वर्णाः ये सन्ति तत्र ग ज द ड ब एते सर्वेपि वर्णाः जश् प्रत्याहारे आयान्ति। यदाभ्यासे चर्च इति सूत्रेण ये तत्र झल वर्णाः सन्ति तत्र झल वर्णेषु तत्र खयां तत्र प्रकृति जशां तत्र
झषाम जशः खयाम चरः तत्राय प्रकृति जशाम प्रकृति जशः प्रकृति चराम प्रकृति चरः इत्युक्तं वर्तते। यदा एतत् कथनमस्ति तर्हि यथा पच धातुः वर्तते एवमेव तप धातुः वर्तते, एवमेव तत्र एवं जन धातुः वर्तते अथवा गण धातुः वर्तते। एतेषु धातुषु केचन धातवः जषादयः सन्ति, केचन चरादयः सन्ति। तत्र खलु अत्र अभ्यासे चर्च इति सूत्रेण प्रकृतिजशां प्रकृतिजशः प्रकृतिचरां प्रकृतिचरः इति न्यायात् अत्रापि आदेशः वर्तते एव। सोऽपि आदेशः लिटि परे एव भवति, तर्हि अनादेशादेर् लिटि इति निषेधस्य तत्र प्रवृत्तत्वात् पच धातोः तप धातोः जन धातोः अत्र कथं या अन्यः कश्चन धातुः एवं भूतः तत्र कथं स्यात्? अत्र एत्वाभ्यास लोपाधिकार्यम् इति प्रश्नः वर्तते भाष्यकारस्य। प्रथम तृतीयादीनाम् आदेशत्वात् आदेशादित्वात् एत्वाभावः, अत्र आदेशादित्वात् अत्र एत्वाभावः स्यात्, एत्वं न स्यात्। तथैव अत्र कैयटः अपि वदति प्रकृतिचरां प्रकृतिचरः प्रकृतिसां प्रकृतिसः इत्यादेशात् इत्त्वम् इत्यादेशादित्वम् वचनं तु रेणुतुः येमतुः इत्यादौ सावकाशम्। अर्थात यत्र एवं स्वरूपं नास्तत्र चरितार्थं भवति। अभ्यासे चर्च इति जश्चरोः प्राप्तयोः स्थानेन तम इति परिभाषया व्यापार प्रदर्शनम् इदं प्रकृतिचरां प्रकृतिचरः प्रकृतिसां प्रकृतिसः इत्युक्तं वर्तते। तदा उच्यते एवं न वा शशिदद्योः प्रतिषेधो ज्ञापको रूपाभेदे एत्व विज्ञानस्य। अत्र एवं अस्ति, अत्र कुल एत्वाभ्यासलोपः भवति। एताभ्यासलोप विधायकानि यानि सूत्राणि तेषु अत एकर्मदासेदार लेटि थलि च शेटि त्रिफल भजत्रपश्च राधो हिंसायां वाज्री भ्रमुत्रसां फणां च सप्तानाम् एतानि सूत्राणि सन्ति। तत्र एकं निषेध सूत्रं वर्तते। न शश ददवादि गुणानां शश धातुः दद धातुः वकारादि धातुः यथा शश धातुः वद धातुः दद धातुः तत्र ददाद देदतुः या दद दाने इति ददते ददाते ददन्ते इति रूपम् अपि चलति। तत्र अत्र एत्वाभ्यास लोपस्य निषेधः वर्तते। कथं निषेधः वर्तते? भवदृष्ट्या कुत्र प्राप्तिरेव नास्ति एत्वाभ्यास लोपस्य। कथमिति? सादेशत्वात्। अत्र आदेश अनादेशादेः लिटि इत्युक्तं वर्तते। अयं तु वर्णः सादेशः वर्तते। कथमत्र प्रवृत्तिः स्यात्? नियमः वर्तते प्रवृत्तौ सत्यां निषेधः। यदा प्रवृत्तिरेव नास्ति तर्हि निषेधः कथं प्रवर्तेत? अतः अत्र दोषः प्रवर्तते। तद्विषये आचार्यः ज्ञापयति यत् न शश दद वादि गुणानाम् इति सूत्रेण यः एत्वाभ्यासलस्य निषेधः प्रवर्तते तेन ज्ञाप्यते यत् रूपाभेदेन ये आदेशादयः न तेभ्यः प्रतिषेधः वर्तते। तात्पर्यं यत्र आदेशेन रूपं भिन्नं भवति प्रकृतेः तत्रैव एत्वाभ्यासलोपस्य प्रवृत्तिर्न भवति।
यत्र च सत्यपि आदेशे रूपस्य भेदः न दृश्यते तत्र तो एतस्य प्रवृत्ति भवत्येव। अतः भाष्यकारः कथयति शशिदद्योः प्रतिषेधो ज्ञापको रूपाभेदे एतो विज्ञानस्य, अर्थात रूपस्य अभेदे एतो विज्ञान अर्थात एतस्य प्रवृत्तिर्भवति। यदयं शशिदद्योः प्रतिषेधं शास्ति तद् ज्ञापयति आचार्यः, आचार्यः नाम पाणिनिः, रूप अभेदेन ये आदेशादयः न तेभ्यः प्रतिषेधः प्रवर्तते इति तात्पर्यम्। अग्रे तावत् एकं वार्तिकं वर्तते अत्र, दम्भ एत्वं, दम्भ एत्वं वक्तव्यं, दम्भ धातुः वर्तते अत्र। ददम्भ देवतु देवो, एत्वं वक्तव्य न एत्वाभ्यास लोपः वक्तव्यं, लोपो वक्तव्य इत्यर्थः। किं पुनः कारणं न सिद्ध्यति, अत्र कथं न भवितुमर्हति, यतो हि नकारस्य लोपे दभ इत्येव तत्र अवतिष्ठते, तेन त्वाभ्यास लोप कार्ये अत एक हलमध्यनादेशादेः सूत्रेणैव अत्र ददाभ देवतु देवीति रूपं स्यात्। किमर्थम् अत्र उच्यते न लोपस्य असिद्धत्वात्, एत्वाभ्यास लोपो कर्तव्यतायां नकारस्य लोपस्य असिद्धत्वं स्यात्। तर्हि अत्र असिद्धत्व तत्र एत्वाभ्यास लोपस्य प्रवृत्ति न स्यात्। यतो हि एतस्य सूत्रस्य विषये यदर्थम अत्र यत् अर्थः सूत्रार्थः अत्र प्रतिपादितः तत्र हलमध्यस्थत्वं युक्तं, किन्तु कीदृशं हलमध्यस्थत्वं ग्राह्यम्, असंयुक्त हलमध्यस्थं ग्राह्यम्। अत्र तु संयुक्त हलमध्यस्थत्वं स्यात् एकारस्य अकारस्य, अतः तत्र एत्वम् अभ्यासलोपस्य न सिद्ध्येत। एतदर्थम् अत्र दम्भ एत्वम् इति वक्तव्यम् इति कथनस्य आशा भाष्यकारस्य। न लोपस्य सिद्धत्वात् असिद्धो न लोपः तस्य सिद्धत्वात् एत्वं न प्राप्नोति। उच्यते नशि मन्यो रलिट्येत्वं, नश धातुः मन धातुः, अत्र अलिटि एतो अलिटि परे अर्थात लिटि पराभावेपि एत्वं वक्तव्यम्। एवं अपरं वार्तिकं वर्तते छन्दस्यामि पचोरपि, छन्दस् विषये अमधातोः पच धातोः अपि एत्वाभ्यासलोपौ वक्तव्यम्। प्रश्नः भवति किमर्थं भवान् एत्थम् इत्थं प्रतिपादयति, किं प्रयोजनम्? अनेशं मेनकेत्येतद् व्येमानं लिङि पेचिरन् यजा येजे वपा वेपे दम्भ एत्वमलक्षणम् इति श्लोकवार्तिकमत्र वर्तते। किं तात्पर्यम् एतस्य वार्तिकस्य? तत्र उच्यते अनेशम् इति रूपं कथं सिद्ध्येत्। अत्र अनेशम् इति रूपं तत्र कुत्रत्यं वर्तते, तत्र एवमस्ति, अत्र नश धातुः लुङ् लकारः मिप् प्रत्ययः, मिप् इति स्थाने अम् इति आदेशः भवति, अनश अम् इति भवति। अत्र चिलि जायते पुषादितालितः प्रश्ने प्रदर्शित सूत्रेण अत्र चिलि इति स्थाने अङ् इति आदेशः भवति। अत्र एत्वे सति अनेशम् इति रूपं जायते। तो छन्दसि अत्र पूर्वेणैव संबन्धात् भाषामेव तत्र भाषायाम् एत्तो न भवति। एवं मेनका इत्यभिभाषायां न भवति। मेनका इत्यत्रापि तादृश कथं मेनका इति रूपं कुत्रत्यं वर्तते।
इत्यत्रापि विचारे यद्यपि एतद् विषये काशिकायां विचारः सञ्जातः तथापि अत्र विचारः करणीयः भवति। मेनका इति मन धातोः आशिषि तत्र कार्यं भवति। अत्र मेनका इति भाषायां नास्ति इति अत्र मन धातोः अत्र लुङ्लकारे तावत् तत्र लङ्लक क्षमतां लिङ्लकारे आशिष लिङ्लकारे अत्र मेन इत्यत्र अत्र वुन् प्रत्ययः भवति। अथ च मन धातोः मकार से एत्वं भवति। वुन् इत्यत्र स्थाने तत्र योर्नाको इति सूत्रेण अगादेशे कृते सति मेनका इति रूपं सिद्ध्यति। टापि कृते एवम् अस्ति तो मेनका इति रूपं तत्र जायते। अत्रापि एत्वं भवति। एवमेव अग्रे तावत् उच्यते व्येमानम् इति। अत्र बी पूर्वकात् अमधातोः ताच्छिल्यादिगणे मत्वा अत्र चानश् प्रत्ययः वर्तते। चानशित्वात् तत्र शप् भवति। तस्य लुक् जायते छान्दसत्वात्। तेन अत्र व्येमान इति अत्र जायते। अत्र एत्वे सति अम् इत्येतत् एत्वं भवति। तेन व्येमानम् इति भवति। लिङ्गि पेचिरन् पच धातोः पचेरन् इति प्राप्ते छान्दसत्वात् तत्र एत्वे ह्रस्वत्वे कृते सति अत्र पेचिरन् इति भवति। यजा येजे वपा वेपे यज धातोः आयेजे वप धातोः आवेपे इति रूपं वर्तते। अत्र आयेजे इति रूपं लङ्लकारस्य वर्तते। अत्र यज धातोः लङ्लकारः अत्र छान्दसत्वात् आडागमः तेन आयज इति वर्तते। अत्र उत्तम पुरुषैकवचने इट् प्रत्यय शपि सति आयज इति भवति। अत्र गुणे आयजे इति भवति। अत्र एत्वे सति आयेजे इति भवति। एवं वप धातोः आवेपे अत्रापि वप धातुः लङ्लकारः छान्दसत्व आडागमः आवप अथ च उत्तम पुरुषैकवचनम् इट् इति अवशिष्यते। अत्र शपि सति आवपे इति भवति किन्तु अत्र एत्वे च कृते सति आवेपे इति जायते। दम्भ एत्वम् अलक्षणम् असिद्धत्वात् न लोपस्य दम्भ एत्वं न सिद्ध्यति तदर्थम् अत्र एत्वे कृते सति देवतुः देभुः इति रूपं जायते इत्थम् अत्र उच्यते। एवं श्नसो रत्वे तकारेण ज्ञायते त्वेत्वशासनम् इति अर्ध श्लोकवार्तिकं वर्तते। श्नशः एत्वम् असिद्धत्वस्य अनित्यत्व ज्ञापनाय अत्र तकारः कृतः। तो स्नसोः अत्वे तकारेण ज्ञायते त्वेत्वशासनम्। अत्र कैयटः कथयति तद् विषये यत् असिद्धत्वस्य अनित्यत्व ज्ञापनाय अत्र तकारः कृतः। नित्ये असिद्धत्वे आसन इत्यादौ आटः असिद्धत्वात् लोपः न भविष्यति इति तन्निवृत्त्यर्थेन तकारेण इति तकारेण स्नसोदत्व तकारेण इत्युक्तं तेन असिद्धत्वात् दम्भः एत्तुं सिद्ध्यति इति तात्पर्यं वर्तते।
किम् एतस्य मुख्यं तात्पर्यमस्ति एतद्विषये वयं विचारयामः। अत्र विषये अत्र यादृशं विधानम् अत्र वर्तते। श्नसोः अत्वेत्तकारेण यत्र श्नशोरत्वेत्तकारेण एवं ज्ञायते त्वेत्वशासनम् असिद्धत्वस्य अनित्यत्वज्ञापनाय अत्र तकारः करणीयः। श्नसोः अत्वे अत्र तकारेण एत्वं करणीयम्। ज्ञायते तु एत्वशासनम् अत्र किं क्रियते? एत्वशासनम् अर्थात् एत्वस्य विचारः क्रियते। नित्ये असिद्धत्वे आसन इत्यादौ आटः असिद्धत्वात् लोपः न भविष्यति इति तन्निवृत्त्यर्थेन तकारेण तेन असिद्धत्वात् दम्भः एत्वं सिद्ध्यति इत्थम् अत्र तात्पर्यम् एतस्य कैयटः अपि तत्र दर्शितवान्। इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र संजायते। अग्रे अपरं सूत्रमस्ति थलि च सेटि। थलि च सेटि इति सूत्रस्य किं तात्पर्यं पूर्वं वयं काशिका दृष्ट्या विचारयामः। काशिकाकारः कथयति थलि च सेटि परतः अनादेशादेः अंगस्य एक हल मध्यगतस्य अतः स्थाने एकारः आदेशः भवति अभ्यासलोपश्च। थलि च सेटि तात्पर्यम् इत्थमस्ति यत् अत एक हल मध्ये अनादेशादे लिटि सूत्रं यद् वर्तते तत् किति ङिति लिटि परे एत्वाभ्यासलोपकार्यं विदधाति। यः पित् प्रत्ययः पित वर्तते सार्वधातुक संज्ञकः वर्तते तत्र सार्वधातुकमपित् इति सूत्रेण तस्य ङिद्वद् भावः भवति। अपि च यः ङित् नास्ति सः एवमपि भूतः यः पित् वर्तते सः ङित् न भवति। भाष्यकारस्य कथनं वर्तते ङिच्च पिन्न पिच्च ङिन्न अर्थात यह पित् भवति सः ङित् न भवति। यश्च ङित् भवति सः पित् न भवति। पिच्च ङित् न पित् च ङित् न ङित् च पित् न एवं ङिच्च पिन्न पिच्च ङिन्न इति एतस्य तात्पर्यम् आयाति। अत्र ये प्रत्ययाः वर्तन्ते तेषु तिवादिषु तिप् सिप् मिप् एते त्रयः प्रत्ययाः पित् प्रत्ययाः वर्तन्ते। अतः अत्र ङित्वस्य अभावात् अत्र किञ्चित् परत्वाभावात् अत्र एत्वाभ्यासलोपस्य प्रवृत्तिः अत एक हल मध्ये अनादेशादि लिटि सूत्रेण भवितुमर्हति। तदर्थं पृथक्तया एतत् सूत्रं कृतं थलि च सेटि। थलि च सेटि परतः अनादेशादेः अंगस्य एक हल मध्यगतस्य अतः स्थाने एकारादेशः भवति अभ्यासलोपश्च तेन पच धातोः पपच थ इत्यवस्थायाम् इडागमे कृते सति अत्र एत्वाभ्यासे लोपे सति पेचित् शेकित् शक् धातोः शेकित् इति भवति। तो अत्र तस्मिन् एव थलि परे एत्वाभ्यास लोपो भवतः यश्च थल सेट् स्यात् अर्थात् इडागम विशिष्टः स्यात्। यत्र इडागमः नास्ति एवं भूतः थल तत्र न भवति। यथा तत्र पपक्थ अत्यतो यत्र वैकल्पिकः इडागमः यदा इडागमः भवति तदा पेचित् इति
यदा इडागमन हो तर्यत्वाभ्यास लोपाभावात् षेट् थलाभावात् पपक्थ इति रूपं तस्य भवति। थल ग्रहणं किमर्थं कृतं वर्तते तत् रोचते विस्पष्टार्थं, विशेषेण स्पष्टार्थं तत्र थल ग्रहणं कृतं वर्तते। अकिंगिदर्थमेतद् वचनम् इति अन्यस्य इटः असंभवात् पूर्वमुक्तं वर्तते। अंगिदर्थम् अकिंगिदर्थं यः कितगित नास्ति तदर्थम् एतद् वचनं वर्तते। अन्यस्य इटः असंभवात्, अन्यस्य इटः तत्र संभवः नास्ति। अत इत्येव अत्रापि अत इति अर्थात् अतः स्थानेव यत्त्वं भवति। येन सूत्राणापि तेन यः कश्चन एवं भूतः धातुः यः अकारोपथः अथवा अकारादिः, अकारोपथः इत्येव विशेष रूपेण मन्तव्यं, यः नास्ति तत्र न प्रवर्तते। यथा दिवधातुः एतस्य दिदेवित् इति रूपं भवति, न तु देवित् इति रूपं भवति। एक हल मध्यगतस्य इत्येव अर्थात एक हल मध्यगतत्वं, न तु द्विहल मध्यगतत्वं अर्थात संयुक्त हल मध्यस्थत्वं न स्यात्। तेन तक्ष धातुः अत्र न प्रवर्तेन ततक्षिथ इत्येव भवति, ररक्षिथ इत्येव भवति। रक्ष धातुः तक्ष धातुः अत्र रेक्षित तेक्षिथ इति इत्वाभासलोपे कृतेन भवति, यथा पेचिथ इति भवति। अनादेशः इत्येव यः सादेशः तत्रापि न प्रवर्तते, यथा चक्रणिथ बभणिथ। एवं रूपेण काशिका ग्रंथे एतस्य सूत्रस्य विषये विचारः सञ्जातः। अधुना वयम् एतस्मिन् सूत्रे भाष्य विषये विचारं कुर्मः। भाष्यकारः एतद् विषये किं कथयति? भाष्यकारः कथयति पूर्वमेव पदकृत्य विषये विचारं कृतवती। सः कथयति सूत्रेऽस्मिन् थल ग्रहणं किमर्थम्, थल ग्रहणस्य का आवश्यकता वर्तते अत्र उच्यते। अत्र प्रश्नः भवति थल ग्रहणं किमर्थम् इति प्रश्नः एव कथं भाष्यकारस्य सञ्जातः। सूत्रार्थ विषये विचारः भवेत्, आरंभे एव पदकृत्य विषये कथं विचारः सञ्जातः। अत्र कैयटः प्रतिपादयति किङिति सेट् एतस्य सिद्धत्वात् षेड् ग्रहणम् अकिङित्यर्थं भविष्यति। अर्थात् किङिति सेट् एतस्य सिद्धत्वं वर्तते। अत्र कीदृशस्य ग्रहणमत्र वर्तते, अकिङिदर्थं भविष्यति। थलेव च सेट् सेटः कित् सेट सेडङ्गिगित् अर्थात् थलि एव अत्र सेट् थल एव अकिङित् भवति। अकिङित् भवति तर्हि अत्र कथं स्यात् तदर्थमेव अयं प्रश्नः। अतएव अत्र वार्तिककारः कथयति थल ग्रहणम् अकिङिदर्थम्। थल ग्रहणमत्र क्रियते किमर्थम्? अकिङिदर्थम्। अकिङिति एत्वं यथा स्यात्, अकिङिति अपि यथा थल इति वर्तते अकिङित् वर्तते। कथम् अकिङिति पूर्वमस्माभिः प्रतिपादितम्। अतः अत्र प्रवृत्तिः तस्य पूर्वसूत्रस्य मुख्यसूत्रस्य न भवितुमर्हेत्। फलतः थल सेटि पृथक्तया एतत् सूत्रमुक्तं, तत् थल ग्रहणमपि कृतं वर्तते। अकिङिति एत्वं यथा स्यात् क्वचित् भवति नैतत् उच्यते, एतत् प्रयोजनं तु न भवितुमर्हति। कथमिति? षेड् ग्रहणमेव अत्र अकिङिदर्थं भविष्यति। षेड् ग्रहणमेव अत्र अकिङिदर्थं भविष्यति। थल ग्रहणस्य किं प्रयोजनं वर्तते? तदा उच्यते इदं तर्हि प्रयोजनं समुच्चयो यथा स्यात्, थल अपि भवतु सेट् अपि सवैव भवतु। थलि च सेट् समुच्चयो यथा स्यात्, थलि च
सेठ च किंगित च सेठ, अर्थात थल प्रत्यय भवतु, सोपि सेठ भवतु। तो थली च सेठ किंग, सेठ सेठ किंगित च सेठ, उभयो ग्रहणं भवति। थली च सेठ किंगित च सेठ एवं रूपेण करणीयम्। एतस्य प्रयोजनं किं स्यात्? अर्थात यह किंगिति सेट वर्तते तत्र पेचि पेचिमित्यत्र स्यात्। एवं अकिंगित सेट यद वर्तते तत्र पेचिति स्यात्। किं प्रयोजनं? पेचिव पेचिम, तत्र पचादिभ्यः इड वचनम् इति वक्ष्यति, तन्न वक्तव्यं भवति, तस्य आवश्यकता न स्यात् इत्यर्थः। तो एवं एतस्य समाधानम् अत्र जातम्। पुनः प्रश्नः आयातः, इह कस्मान्न भवतु लुलभित, अत्रापि भवेन्नाम। तदा उच्यते गुणस्य न इति प्रच्छेदात् गुणस्य न भवति इति प्रच्छेदः अग्रे कथितः वर्तते। तर्हि अत्र न भवति गुणस्य तत्र सत्त्वात्। तदा उच्यते इहापि तर्हि न प्राप्नोति पेचित् शेकित् इत्यत्र। कथमत्र? अर्थात् गुणस्य यः आकारः इत्येव तद् विज्ञायते। गुणस्य यः आकारः यदा इत्थमुच्यते तदा अत्र गुणः वर्तते, अत्र न स्यात्। तर्हि एवमपि शशरिथ अत्रापि प्राप्नोति, तद् गुणस्यैव एषः आकारः, तर्हि अत्रापि गुणः एव भवति। प्रश्नः भवति कथं भवान् इत्थं वदति? उच्यते वृद्धिर्भवति गुणो भवति, वृद्धिर्भवति गुणोर्भवति। तत्र ऋकारस्य स्थाने रेफ शिरा गुणवृद्धि संज्ञकः निर्वर्तते। रेफ शिरः, रेफः शिरसि यस्य, असौ रेफ शिरः गुणश्च गुणसंज्ञकः वृद्धि संज्ञकः, गुणवृद्धि संज्ञकः निर्वर्तते। गुणसंज्ञा गुणश्च वृद्धि से गुणवृद्धि, गुणवृद्धि एते संज्ञे स्तः यस्य सः, या एवं वक्तुं शक्यते। हाँ, तत्र संज्ञकः तेन द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमेव संबध्यते इति रीत्या गुणसंज्ञकः वृद्धिसंज्ञकः यः वर्तते सः रेफ शिरः वर्तते इति तस्य तात्पर्यमायाति। अथवा अत्र आचार्यः किमपि भिन्नं समाधानं प्रस्तौति। आचार्य प्रवृत्तिर्ज्ञाप्यते नैतज्जातीयकानाम् एत्वं भवति यदयं त्रिफल भजत त्रपश्च इति त्रिग्रहणं करोति। अर्थात अत्र ऋकारान्तः ये धातवः सन्ति तद् विषये अत्र एत्वाभ्यासलोपस्य प्राप्तिरेव नास्ति। कथं नास्ति? यतोहि चेत सामान्येन सूत्रेण प्रवृत्ति स्यात् तर्हि एत्वाभ्यासलोप विधानाय पृथक्तया त्रिफल भजत त्रपश्च इत्युच्यते त्रिग्रहणस्य प्रयोजनं न सिद्ध्येत। अत्र यत् त्रिग्रहणं भाष्यकारः सूत्रकारः करोति तेन ज्ञायते यत् ऋकारान्तस्य धातोः अत्र अनादेशादेः लिटि परे तत्र एत्वाभ्यासलोपः लिटि न प्रवर्तते, तेन अत्र दोषः न जायते। एवं रूपेण भूयान् विचारः एतस्मिन् सूत्रे वर्तते। अग्रे तावत् सूत्रं वर्तते राधो हिंसायाम्। राधो हिंसायाम् इति सूत्र विषये अत्र काशिकाकारः कथं प्रतिपादयति पूर्वं काशिकाग्रन्थं पश्यामः, अनन्तरं भाष्यग्रन्थं पश्यामः। अत्र काशिकाकारः सम्यक्तया एतस्मिन् सूत्रे स्वीयं विचारं प्रस्तौति। राधो हिंसायाम् अर्थे अवर्णस्य एकारः आदेशः भवति, अभ्यासलोपश्च लिटि किंगिति परतः थलि च सेठि। अर्थात हिंसार्थकः यः राध धातुः अथवा हिंसार्थे विद्यमानः यः राध धातुः तस्य यः अवर्णः तस्य स्थाने एकारः आदेशः भवति, यः अभ्यास संज्ञकः अंशः वर्तते तस्य लोपः भवति,
इंगिति लिटि परे सेटि थलि च परे तात्पर्यं किमस्ति अत एक हलमध्यानादेशादेर् लिटि इति सूत्रम् अथ च थलि च सेटि च सूत्रम् उभयोः अनुवृत्तिर् अत्र जाते तेन अयम् अर्थः सम्पद्यते सूत्रस्य तेन राध धातोः अत्र अपपूर्वक राध धातोः अत्र लिट् लकारे अपरराध अपरेधतुः अपरेधुः अपरेधिथ इति भवति रराध रेधतुः रेधुः तो अत्र रेधतुः रेधुः अपपूर्वकात् अपरेधुः अपरेधतुः अपरेधुः अत्र एत्वाभ्यास लोपः अनेन सूत्रेण जायते अपरेधिथ अत्र सेट् थलि परे अपि भवति अनेन सूत्रेण प्रश्नः भवति अत्र हिंसार्थः कथं चितः वर्तते किमर्थं राधि इति हिंसायां वर्तते स्वयमेव स्यात् तत्र राधो हिंसायां कथनस्य किं तात्पर्यं तात्पर्यम् इत्थम् अस्ति यत्र राध धातुः राध साध संसिद्धौ संसिद्धि अर्थे भी वर्तते तो तत्र सिद्धार्थ विषये तस्य प्रवृत्तिर् न भवेत् हिंसार्थ विषयक यः राध धातुः तस्य प्रवृत्ति सा तस्य तात्पर्यम् हिंसायां किं रराधतुः रराधुः रराधिथ तत्र न प्रवर्तते अत इत्येतत् इहोपस्थितं तपरत्वकृतम् अपास्य काल विशेषम असंभवात् अवर्ण मात्रं प्रतिपाद्यते प्रश्नः भवति अत्रापि अत एक हलमध्यादेशादेर् लिट् इति सूत्रात् अत इत्यस्य प्रवृत्तिः स्यात् अत्र तु ह्रस्ववर्णः नास्ति तर्हि कथम् अत्र एत्वं स्यात् इति प्रश्नः जायते तद्विषये काशिकाकारः वदति अत इत्येतत् इह उपस्थितं तपरत्वकृतं तपरत्वस्य अपास्य नाम तस्य शक्तिम् अस्वीकृत्य काल विशेषम असंभवात् अवर्ण मात्रं प्रति काल विशेषः द्विमात्रिक एकमात्रिक काल विशेषस्य अत्र असंभवात् अत्र आकारः अवर्ण मात्रस्य प्रतिपादकः भवति तेन अवर्णस्य स्थाने भवति इत्युक्तं वर्तते अथवा स्नाभ्यस्तयोरातः इत्यनुवर्तते आतः इति येन स्नाभ्यस्तयोरातः इति आतः इत्यस्य अनुवृत्तिः अत्र सत्त्वात् दीर्घस्य आकारस्थाने त्वं भवति इत्यपि अर्थः भवितुमर्हति एकः मध्ये वा यः सः स्थानि भविष्यति एकः मध्ये वा यः सः स्थानि भविष्यति स कथं भवति एवं रूपेण अत्र काशिकग्रन्थे सम्यक्तया एतस्य प्रतिपादनं वर्तते अस्तु तर्हि पश्यामस्तव वयं भाष्यग्रन्थं भाष्यकारः अत्र किं विचारयति भाष्यकारः कथयति राधो हिंसायाम् इति सूत्रविषये राधादिषु स्थानि निर्देशः राधादिषु स्थान निर्देश अत्र करणीयः राधादिषु स्थान निर्देशः कर्तव्यः उच्यते कस्यावश्यकता तस्य स्थान निर्देशस्य अत एकः मध्याह्नादेशादेर् लिट् इति सूत्रस्य तद् अनुवृत्तिर्भवति तेन ह्रस्वस्य कार्यस्य स्थाने आदेशः भवति इति सिद्ध्यति अतः न कर्तव्यः एकर्मदि इति वर्तते यद्येवं त्रेषु त्रेषु रसशब्दस्यैव एत्वं प्राप्नोति रेत्वस्य प्राप्नुयात् उच्यते अस्तु अलोन्त्यस्य विधयः भवन्ति इति अकारस्य भविष्यति भवतु नाम अलोन्त्यस्य विधयः भवन्ति तर्हि अकारस्यैव स्यात् अन्यस्य न स्यात् अकारः त्रस् धातोः अकारः एव वर्तते तत्र स्यात् अन्यत्र न स्यात् उच्यते तत्र यः अत्र अकारः सः अनर्थकः कथं स्यात् अनर्थके अलोन्त्य विधिः न इत्येव न प्राप्नोति अनर्थके अलोन्त्य विधिर्न भवति इति निषेधः अत्र प्राप्नोति उच्यते नैतस्याः सन्ति परिभाषायाः पूर्वने अनर्थके अलोन्त्य विधिर्न एतस्य परिभाषा अत्र प्रयोजनमेव नास्ति किमपि
अतः अत्र एतस्याः परिभाषा प्रवृत्तिर्न स्यात् फलतः अत्र रेफस्यैव त्वं प्राप्नोति तदा उच्यते अतः इति वर्तते। उच्यते अतः इति वर्तते तर्हि राधित्यत्व तु ह्रस्वः अकारः नास्ति, कथं प्रवृत्तिः स्यात्? एवमपि राधेर्न प्राप्नोति। उच्यते आकार ग्रहणमपि प्रकृतम् अनुवर्तते, आकार ग्रहणस्यापि तत्र अनुवृत्तिः भवति। क्व प्रकृतम्? श्नाभ्यस्तयोराता हि सूत्रेण आता इत्यस्य अनुवृत्तिर्भवति। अथवा स्नसोरल्लोपः इत्यत्र तपर्करणं यद् तत्प्रत्याख्यायते तत्प्रकृतम् इहानुवर्तते। यदि तदनुवर्तते तर्हि अत एक अनुवदनादेशालिटि अस्य चेति अवर्ण मात्रस्यैव एत्वं प्राप्नोति, अर्थात उभयोः अतः अनुवृत्तिर्भवति। अश्नाभ्यस्तयोः इत्यत्रापि अतः इत्यनुवृत्तिर्भवति। अथ च अत एक अनादेशादेर् लिट् इति सूत्रादपि अतः इत्यनुवृत्तिर्भवति। तेन किं स्यात्? तेन उभयोः अत शब्दयोः अत्र अवर्ण मात्रस्य ग्रहणं भवति, अर्थात अवर्ण मात्रस्य चाहे ह्रस्वो वा भवेत् दीर्घो भवेत् सर्वत्र तत्र एत्वं प्राप्नोति। तेन तेन सूत्रमाध्यमेन अकारेण तपरेण अवर्णं विशेषयिष्यामः, अकारेण तपरेण अवर्णं विशेषयिष्यामः। अस्य अतः अर्थात अस्य अवर्णस्य राध धातोः अवर्णस्य एत्वं भवति, अभ्यासलोपस्य भवति इति अर्थः तस्य निष्पद्यते। इह इदानीम् अस्य इत्यनुवर्तते अतः इति निवृत्तम्। अस्य इत्यस्य अनुवृत्तिः भवति, अतः इत्यस्य अनुवृत्तिः न भवति, तेन न कश्चन दोषः। तो एवं रीत्या एतस्यापि सूत्रस्य सम्यक्तया प्रतिपादनं भगवता भाष्यकारेण विहितम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।